श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि श्रीमल्लक्ष्मणयोगीन्द्रसिद्धान्तविजगध्वजम् विश्वामित्रकुलोद्भूतं वरदार्यमहं भजे श्रीमल्लक्ष्मणयोगीन्द्रसिद्धान्तविजगध्वजम् विश्वामित्रकुलोद्भूतं वरदार्यमहं भजे सर्वतन्त्रस्वतन्त्रागसिंहाय कविवादिनां वेदान्ताचार्यवर्याय वेङ्कटेशाय मङ्गलम् नभस्यवासिश्रोणाय भवतीर्नाय सूरये विश्वामित्रान्वयायास्तु वेङ्कटेशाय मङ्गलम् पितागस्यानन्दसूरिः पुण्डरीकाक्षगज्वनः पौत्रोऽगस्तनगस्तोतारम्भायास्तस्य मङ्गलम् वेङ्कटेशावतारोऽयं तद्गण्ठां शोधवा भवेत् यतीन्द्रां शोधवेत्येवं वितर्क्यायास्तु मङ्गलम् श्रीभाष्यकारः पन्थानमात्मनादर्शितं पुनः उद्धर्तमागतो नूनं इत्युक्तायास्तु मङ्गलम् यो बाल्ये वरदार्यस्य प्राचार्यस्य परां दयाम् अवाप्य वृद्धिं गमितस्तस्मै योग्याय मङ्गलम् रामानुजार्यादात्रेयात् मातुलात् सकला कलाः अवापविंशत्यब्धे गस्तस्मै प्राज्ञाय मङ्गलम् श्रुतप्रकाशिका भूमौ येनादौ परिरक्षिता प्रवर्तिता च पात्रेषु तस्मै श्रेष्ठाय मङ्गलम् सांस्कृतेभिर्द्राविडेभिर्बह्वेभिर्कृतिभिर्जनान् यस्तमुज्जीवगामास तस्मै सेव्याय मङ्गलम् यः ख्यातिलाभपूजास विमुखो वैष्णवे जने क्रयणीकदशां प्राप्तस्तस्मै भव्याय मङ्गलम् यस्मादेव मया सर्वं शास्त्रमग्राहिणान्यतः तस्मै वेङ्कटनाथाय पवनाथाय मङ्गलम् पित्रे ब्रह्मोपदेष्ट्रे मे गुरवे दैवताय च प्राप्याय प्रापकायास्तु वेङ्कटेशाय मङ्गलम् पित्रे ब्रह्मोपदेष्ट्रे मे गुरवे दैवताय च प्राप्याय प्रापकायास्तु वेङ्कटेशाय मङ्गलम् यः कृतं वरदार्येण वेदान्ताचार्य मङ्गलम् आशास्तेऽनुदिनं सोऽपि भवेन्मङ्गलभाजनम् यः कृतं वरदार्येण वेदान्ताचार्य मङ्गलम् आशास्तेऽनुदिनं सोऽपि भवेन्मङ्गलभाजनम् भाद्रपदमासकत विष्णुविमर्लक्षे वेङ्कटमहीद्रपतितीर्थदिनभूते प्रादुरभवज्जगति दैत्यरिपुघण्टा हन्तकवितार्किकमृगेन्द्रगुरुमूर्त्या सशङ्खचक्रलाञ्छनस्तदूर्ध्वपुण्ड्रमण्डितः सखण्डलग्नसत्तुलस्त्यनर्घपद्ममालिकः सितान्तरीयसूत्तरीययज्ञसूत्रशोभितोपमाविरस्तु मानसे गुरुस्थ वेङ्कटेश्वरः अनन्तसूरिसूनवे उपात्त सर्वशासनाय हन्तवर्षविंशतो पुनः पुनर्नमस्क्रियास्तु वेङ्कटेशसूरये कवितार्किककलभव्रजकबलीकृतसिंहम् कमलापतिकरुणारसपरिवर्धितबोधम् यतिनायकपदपङ्कजयुगलीपरतन्त्रम् भजमानसबुधवेङ्कटपतिदेशिकमनिशम् गुरोवादिहंसाम् बुधाचार्यशिष्ये जनाभक्तिहीना गतीन्द्राप्रिया स्युः यतीन्द्राप्रिया विष्णुकारुण्यदूराः कुतो मुक्तिवार्ता हि तादृग्विधानाम् वेदे सञ्जातखेते मुनिजनवजने प्राप्तनित्यावपाने सङ्कीर्णे सर्ववर्णे सतितदनुगुणे निष्प्रमाणे पुराणे मायावादे समोदे कलिकलशवशाच्छून्यवादे विवादे धर्मत्राणाय यो भूत्सदयति भगवान् विष्णुघण्टावतारः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः वादिद्विपशिरोभङ्गपञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथार्यश्चिरं विजयतां भुवि श्रीमते निगमान्तमहादेशिकाय नमः।